ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। श्रीमद्भगवद्गीता ध्यानम् पार्थाय प्रतिबोधिता भगवता नारायणेन स्वयं व्यासेन कथिता पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणी भगवती अष्टादशाध्यायिनी अम्बा त्वामनुसन्दधामि भगवद्गीते भगवद्वेषिणी नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविद्यायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोक्ता गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं भीष्मद्रोणतडा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोतीर्णा खलु पाण्डवैरनदी कैवर्तः केशवः पाराशर्यवस सरोजमबलं गीतार्थगन्धोत्कटम् दानाख्यानगकेशरं हरिकथा सम्बोधना बोधितम् लोके सज्जन सत्पदैरहरः पेपीयमानं बुधा भूयात् भारत पङ्कजं कलिबल प्रध्वंसिनः श्रेयसे मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् परमानन्दमाधवम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थितदग्धतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुसुरासुरगणाः देवाय तस्मै नमः देवाय तस्मै नमः इति श्रीमद्भगवद्गीता ध्यानं समाप्तम्। ओम श्री कृष्ण परब्रह्मणे नमः। ओम श्री परमात्मने नमः। अथ प्रथमोऽध्यायः अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामका पाण्डवा चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणामाचार्यमगतिं च मों व्यूधां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र सूरामहेश्वासा भीमार्जुनसमायुधि युयुधानो विराटच्च द्रुपदच्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान्
पुरुजित्कुद्दिभोजच्च सैप्यच्च नरपुङ्गवः युधामन्युच्च विक्रान्त उत्तमौजाच्च वीर्यवान् सौभद्रो द्रौपदेयाच्च सर्व एव मकारताः अस्माकं तु विशिष्टाये तानिबोधद्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमिते भवान् भीष्मच्च कर्णच्च कृपच्च समितिञ्जयः अश्वत्थामा विकर्णच्च सौमदत्तिस्तथैव च अन्ये च भगवत्सूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रकरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि धस्य सञ्जनयन् हर्षं कुरु वृद्ध पितामहः सिंहनाथं विनद्योच्चैः शङ्खं तत्मौ प्रतापवान् ततः सङ्घाच्च भैर्यच्च पणबाणकहोमुखाः शः शैवाप्य हन्यन्त सप्तस्तु मूलोऽभवत् ततः श्वेतैर्हयर्युक्ते महति स्यन्तने स्थितौ माधवः पाण्डवः चैव दिव्यौ शङ्खौ प्रदत्मधुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दत्मौ महाशङ्खं भीमकर्मा बृहोदरः अनन्तविजयं राजा कुन्ती पुत्रो युधिष्ठिरः नहुलः सहदेवश्च सुघोषमणिपुष्पकौ कास्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टं युम्नो विराडश्च शात्यकेच्छापराजितः त्रिपदो द्रौपदेया च सर्वशः पृथिवीपते सौभद्रश्च महाभागुः शङ्खान् तत्मु पृथक् पृथक् शाखोषोधार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथ्वीं चैव तुमुलोऽभ्यनुनादयन् अदव्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कविध्वजः प्रवृत्ते शस्त्रसंहते धनुरुद्यम्य पाण्डवः ऋषिकेशं तथा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युध यावदेधान्निरीक्षेऽहं योद्धुं कामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् वेशेऽहं या एधेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच हेममुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणः प्रमुखतः सर्वेषां च महिषिताम् उवाच भरतः पश्यैतान् समभेदान् कुरुनिति तत्र पश्यत् स्थितितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वसुरान् सुहृतश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनावस्थितान् कृपया परयाविष्टः विषीतन्नितमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षस्य च जायते गाण्डीवं श्रंसते हस्तात् त्वक्चैव परितक्ष्यते न च शक्नोम्यवस्थातुं भ्रमदि
प्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे नाकाङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नः येषामर्थे काङ्क्षितं नः राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणानां सत्यत्वा धनानि च आचार्य पितर पुत्रः तथैव च पितामहाः मातुला स्वसुरा पौत्राः श्याला सम्बन्धिनस्तथाम् एतान्न हन्तुमिच्छामि ज्ञेतोऽपि मधुसूदन अभित्रैलोक्यराज्यस्य हेतो किं नु मही कृते निहत्य धार्तराष्ट्रान्नः का कापीर्तिष्या जनार्दन पापमेवाश्रयेतस्मान् हत्वैता नाततायिनः तस्मान्नार्हा हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याम माधव यद्यप् यद्यप् यद्यप्येतेन पश्यन्ति लोभोपगतः सेतसः कुलक्ष्य कृतं दोषं मित्रद्रोहे च पातकं कथं नज्ञेन माभिः पापादस्मान् निवर्तितुं कुलक्ष्य कृतं दोषं पर्पश्यत् बिर्जना प्रपश्यद्भिर्जनार्दन कुलक्षे प्रणश्यन्ति कुलधर्म सनातनाः धर्मे नष्टे कुलं कृतस्नम् अधर्मोभिवत्युत अधर्माभिभवात् कृष्ण प्रतुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलग्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेदै कुलग्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्मा च शाश्वताः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुम अगोपदमगत्पापं कर्तुं व्यवसिता वयम् यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतीकारं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य ससरं चापं शोकं संविघ्नमानसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। ॐ श्रीकृष्ण परब्रह्मणे नमः। ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विसीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच
कुतस्त्वाकस्मलमिदं विसभे समुपस्थितम् अनार्यजुष्टभस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं भास्मगमपार्थ नैतत्त्वय्युपपद्यते क्षूत्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप अर्जुन उवाच गतं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन गुरुण गत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपि कलोके अत्वार्थकामांस्तु गुरूणिकैव भुङ्जीय भोगानुदिरप्रदिग्धान् न चैतद्विद्मकतरणो गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः देवस्थिता प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपगतस्वभावः पृच्छामि त्वां धर्मसम्पूर्णचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् यच्छोगमुच्चोसनमित्रियाणाम् अवाप्य भूमामसपत्नवृद्धम् राज्यं सुराणामपि चाधिपत्यम् सञ्जय उवाच एव भुक्त्वा ऋषिकेशं गुडाकेशं परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रकसन्निव भारत सेनयोरुभयोर्मध्ये विसीदन्तमिदं वचः श्रीभगवानुवाच असोच्यानन्वसो सत्त्वं प्रज्ञावादं च भाषसे गता कथासु च नानुशोसन्ति पण्डिताः न त्वेवाहं चातुनासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् ते हि नोऽस्मिन् यथा तेहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय दुःखताः आगमापायिनो नित्याः तां स्थिति शिक्ष्व भारत यं हि न व्यत्यन्त्यते पुरुषर्षभ समदुःखाशुकं धीरं सोमृतत्वाय कल्पते नासदो विद्यते भावः न भावो विद्यते सतः उभयोरपि दृष्टोऽनन्तः ध्वनयोः सत्त्वतदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततम् विनाशमव्ययस्याच्च न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्भोक्ता योक्ता शरीरिणः अनासीनो प्रमेयस्य तस्मात् युयुत्स्व भारत ययेनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्त्ये हन्यमाने शरीररे वेदा विनाशिनं नित्यं येन मजमव्ययम् कथं स पुरुष पार्थ कं खादयति हन्तिकम् वाशांसि जीर्णानि यथा विकाय नवनिगृह्णाति नरोपराणि तथा
तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं सिन्दन्ति शस्त्राणि नैनं दहति पावकं न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अच्छेद्योऽयं मदाह्येयो योऽयम् अक्लेद्यो यो शोष्य एव च नित्य सर्वकथास्थाणु हि अचलोऽयं सनातनः अव्यक्तोऽयम् चिन्त्योऽयम् अविकार्यो योऽयमुच्यते देवं विदित्त वैनं नानु शोषितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वां महाबाहो नैवं शोचितुमर्हसि जातस्य हि धृत्वो मृत्युः धृत्वं जन्म मृतस्य च तस्माद् परिहार्येते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तानि तन्नान्येव तत्र का परिदेवतानाम् आचार्यवत् पश्यति कश्चिदेनम् आचार्यवत् वदति तथैव चान्यः आचार्यवच्चैनमन्य शृणोति श्रुत्वा येनं वेद न चैव कश्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि सावेक्ष्य न विकम्पितुमर्हसि धर्म्यातियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते चतुष्या सोपपन्नं स्वर्गद्वारमपावृतं सुखिन क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अतेष्वेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यति ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तं चापि भूतानि कथयिष्यन्ति देव्यायां सम्भावितस्य सा कीर्तिः मरणादतिरिच्यते भयात् रणातु भरतं मम्यन्ष्यन्ते त्वामहारथाः येषां सत्वं बहुमहतः भूत्वा यास्यसि लाघवम् मीटिंग अवाच्य वादां च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मात् दुष्टिस्त कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे शमे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि येषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमणासोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः येकेह कुरुनन्दनः बहुसाहाह्यनन्दा च बुद्ध्यो व्यवसायिनां यामिमां पुष्पितां वाचं
प्रवदन्ति विभज्जितः वेदबाधरदापार्थ नान्यदस्तीति वादिनः कामात्मानस्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्यकदिं प्रति भोगैश्वर्य प्रशक्तानां दया पकृतचेदशां व्यवसायात्मिका बुद्धिः समाधौ न वितीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्य भवार्जुन नित्वन्तवो नित्यसत्त्वस्तः निर्योगः क्षेम आत्मवान् यावानत्त उदपाने शर्वतः सम्प्लुतोदके तावान् सर्वेषु भेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्म फलहेतुर्भूः मा ते शङ्कोस्तव कर्मणि योगस्तः कुरु कर्माणि शङ्कं त्यक्त्वा धनञ्जय सिद्ध्योः समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणमन्विच्य कृपणा फलहेतवः बुद्धियुक्तो जहातीह उभे शुक्रदुष्कृते तस्मात् योगाय युज्यस्व योगकर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिव्यतिधरिष्यति तदा गन्धासि निर्वेदम् श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्नाते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तथा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थिततिहिं प्रभाचेत किमासीत व्रजेत किं श्रीभगवानुवाच प्रजहाति यथा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना दुष्टः स्थितप्रज्ञस्तदुच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागः भयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानपि स्नेहः तत्तत् प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि धस्य प्रज्ञा प्रतिष्ठिता यदा संहरते सायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणि क्रियादेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य ते हिनः रसभर्जं रसो यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विवच्चितः इन्द्रियाणि प्रमादीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वसे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपचायते प्रसन्नचेतसो ह्यासु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः सात्विकी अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते ततस्य हरति प्रज्ञा वायुर्नावमिवाम्भसि तस्मात् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी
यस्यां जागृति भूतानि साडि सा पश्यतो बुडेः आपूर्यमाणमचल प्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमां चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा श्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः यदक्षरपदप्रश्नं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चारिक्तानि समक्ष्व पुरुषोत्तम ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदक्ष्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ